वायुभ्यस्तवो नमो नमः सक्षद्रोत्रकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः पुण्यष्टेभ्यो निषादेभ्यस्तवो नमो नमः ईश्वरभ्यो दन्तभ्यस्तवो नमो नमो मृगयभ्यस्वनेभ्यस्तवो नमो नमः स्वाभ्यस्वरेभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च चितिगन्धाय च नमः प्रवर्तिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वये च नमो गिरिशाय च शिविविष्टाय च नमो मेघुष्टमाय च श्रमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ध्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः सेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो कृष्णवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो विषङ्गिणे च शुद्धमते च नमः श्रीक्ष्णेश्वरे च युधिने च नमः स्वायुधाय च धन्वने च नमः स्मृत्याय च भक्त्याय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैषन्नाय च नमः गोप्याय च वक्त्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च भक्त्याय च नमो वाद्याय च रेष्म्याय च नमो वासव्याय च वासुवाय च सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च वशमदये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्वे च हनीयसे च नमो वृक्षेभ्यो ऋषेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीभ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रदलनाय च उत्तरणाय च नमः